श्रीनवनागस्तोत्रम्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठेन्नित्यं प्रातःकाले विशेषतः। सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः। सर्वबाधा विनिर्मुक्ता सर्वत्र विजयी भवेत्। सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ॐ नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं सम्पूर्णम्।